सूर्याश्वैर्मसजास्तथा गुरवः शार्दूलविक्रीडितम्। शार्दूलस्य विक्रीडितं विक्रीडितं नाम उन्मत्ततया क्रीडनं। शार्दूलः नाम व्याघ्रः। व्याघ्रस्य विक्रीडितं क्रीडनं यथा स्यात्, व्याघ्रस्य क्रीडा प्रायः अस्माभिः न दृश्यते। अस्माभिः शुनकानां क्रीडा दृश्यते। शार्दूलविक्रीडितं तावत् गाम्भीर्यमस्ति इति तु अस्मिन् छन्दसि तदपि दृश्यते। छन्दः बहु सुन्दरं, बहु प्रसिद्धातिप्रसिद्धं छन्दः शार्दूलविक्रीडितं। पुनः बहु सुन्दरम्। पद्यं कर्तुमपि एतत् छन्दः अत्यन्तम् अनुकूलं भवति। सर्वत्र सर्वस्मिन् काव्ये सर्वत्रापि अस्य प्रयोगः अस्ति। नाटके, चम्पूकाव्ये शार्दूलविक्रीडितं बहु प्रसिद्धं छन्दः। स्तोत्रकाव्येषु बाहुल्येन प्रयोगः अस्य। बहवः शार्दूलविक्रीडितछन्दः प्रियाः सन्ति। शार्दूलविक्रीडितं छन्दः मम इष्टम् इति कथयन्ति। तत् वास्तविकमपि अस्ति। शार्दूलविक्रीडितवृत्तमेव तादृशम्। मसजाः सतता मगणः सगणः जगणः सगणः तगणः तगणः एते गणाः सगुरवः। अन्ते एकः गुरुः तिष्ठति। गुरुयुक्ताः मसजसतताः। सूर्याश्वैः इति उक्तः। सूर्यशब्देन 12 वर्णः स्वीक्रियते। 12 आदित्याः प्रसिद्धाः पुराणे। 12 वर्णे एकः विरामः इति स्थानम्। अश्वशब्देन 7 संख्या गृह्यते। पुनः ततः सप्तमाक्षरे अर्थात् पादस्य अन्ते। तथा सूर्याश्वैर्मसजास्तथा गुरवः विरामः। 12 वर्णाः तत्र भवन्ति। परं शार्दूलविक्रीडितं 7 वर्णाः पुनः। 19 वर्णात्मकं छन्दः शार्दूलविक्रीडितम्। सूर्याश्वैर्मसजास्तथा गुरवः। प्रायः अस्य छन्दसः बहवः श्लोकाः शाकुन्तले उपलभ्यन्ते। भवतां ग्रन्थे कश्चन श्लोकः स्यात्, ग्रन्थस्थः एव श्लोकः परीक्षायां स्यादिति नास्ति। यत्किञ्चित् उदाहरणं लक्षणेन समन्वयमानं यत्किञ्चित् लक्ष्यपद्यं भवितुमर्हति। स्वयं कृतमपि पद्यम् उपस्थापयितुं शक्यम्। लक्ष्यपद्यं भवति वा न भवति, शुद्ध्युपास्य इत्येव लेख्यमिति नास्ति। तथा कश्चन वैयाकरणः कथयति चेत् कूपमण्डूकः कठोरशब्दः तथैव प्रयोक्तव्यम्, अन्यथा तेषां परिवर्तनं न भवति। तादृशानां जनानां परिवर्तनं न भवति। इको यणचि शुद्ध्युपास्य। नियन्त्रणं कर्तुं भवान् कः? दिग्दर्शनार्थं शुद्ध्युपास्य इति दीक्षितैः उक्तम्। अत्रापि तथैव। सूर्याश्वैर्मसजास्तथा गुरवः शार्दूलविक्रीडितम्।
शाकुन्तलस्य कः श्लोकः अस्ति? नीवारा शुकगर्भकोटरमुखभ्रष्टा अत्र यदि नियमः सम्यक् न परिपालितः अस्ति, किन्तु अस्माभिः तथा सम्पादनीयं। नीवारा शुकगर्भकोटरमुख नीवारा शुककोटरार्भकमुख भ्रष्टास्तरूणामथः एवं पठनीयम्। पदच्छेदः साक्षात् नास्ति तत्र, उच्चारकाले तथा कर्तव्यं भवति। कविः तत्सर्वं परिशील्य एव कुर्यात्। नीवारा, किन्तु अत्र छन्दोभङ्गरूपेण न अनुभूयते, कदाचित् छन्दोभङ्गरूपेण अनुभूयते। नीवारा मुखभ्रष्टाः तरूणामथः प्रस्निग्धाः क्वचिदिङ्गुली फलभितः सूच्यन्त एवोपलाः विश्वासोपगमादभिन्नगतयः शब्दं सहन्ते मृगाः तोयासारपथाश्च वल्कलशिखा। अत्र वल्कलशिखा निश्यन्दरेखाङ्किताः, वल्कलशिखा निश्यन्दरेखाङ्किताः इति छन्दो नियमानुसारेण पठितुं न शक्यः, विरामः आवश्यकः। अपरः श्लोकः अपि अस्ति, यास्यत्यद्य शकुन्तला, नेक्स्ट् अस्ति। नेक्स्ट् भवतामस्ति। यास्यत्यद्य शकुन्तलेति हृदयं संस्पृष्टमुत्कण्ठया कण्ठस्थं विदबाष्पवृत्तिकलुषं चिन्ताजडं, बहु सम्यक् अस्ति। चिन्ताजडं दर्शनं वैक्लव्यं मम तावदीदृशमिदं स्नेहारण्यौकसः पीड्यन्ते गृहिणः कथं तनया विश्वेशदुःखैर्नवैः। शाकुन्तले पूर्वभागे एव बहवः श्लोकाः सन्ति। क्षामक्षामकवकवकपोलमाननमुरः काठिन्यमुक्तस्तनम्। क्षाम सपोल मानन मुरः काठिन्य मुक्तस्तनम। और नीचे ही लेख्यम क्षाम क्षाम क पो ल मा मा न मु रह काठिन्य मुक्तस्तनम। अत्र छन्दसः लक्षणे उक्तं म स मगणः सगणः मगणः सर्वगुरुः मगणः सगणः लघुः लघुः गुरुः सलगम मगणः सगणः। जगणः जाभान लघुः गुरुः लघुः पुनः सगणः तगणः तगणः एकः गुरुः। अंते
सूर्याश्वैः सूर्यः शब्देन द्वादश संख्या सूर्यः इति शब्देन द्वादश संख्या गृह्यते 12 अक्षराणि अत्र सूर्या क्षाम क्षाम कपोलमाननमुरः मुरः काठिन्य इति समस्तपदं न भवति काठिन्यमुक्तस्तनम् उरः इत्येव अन्वयः पुनः सप्तवर्णाः अवशिष्टाः भवन्ति सूर्याश्वैः सूर्यैः द्वादशभिः आदित्यैः एकः खण्डः पूर्यते इत्यर्थः छन्दसः अपरः खण्डः यः अस्ति पादस्य सः अश्वैः सप्तभिः वर्णैः पूर्यते सूर्यैः एकः खण्डः पूर्यते अश्वैः अन्यः खण्डः पूर्यते स्टेप् द्वयं कल्प्यते यति स्थानमिति स्पष्टं तत् शार्दूलविक्रीडित छन्दः भागवतेऽप्यस्ति भागवतस्य प्रारम्भिकश्लोक एव शार्दूलविक्रीडितछन्दसा भवति एवं बहुत्र अस्य स्वीकारः बहुत्र गीतगोविन्दादि गीतकाव्येषु अपि शार्दूलविक्रीडितछन्दसः श्लोकाः लभ्यन्ते पार्थाय प्रतिबोधितान् ते श्लोकाः कस्य इति भवद्भिः ज्ञायते वा पार्थाय प्रतिबोधितान् इति आरभ्य दृश्यन्ते खलु पाराशर्य वचःसरोजममलं गीतार्थगन्धोत्कटम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः अहं चिन्तयामि ममापि तथा स्पष्टता नास्ति मधुसूदनसरस्वती विरचितश्लोकाः इति मन्ये मधुसूदनसरस्वती विरचिताः श्लोकाः गूढार्थदीपिका व्याख्यानमस्ति खलु तेषाम् बहु प्रसिद्धाः श्लोकाः अद्वैतामृतवर्षिणीं भगवतीम् इत्यस्ति तत्र द्वैतिनः द्विधा पठन्ति सद्वैतामृतवर्षिणीं भगवतीम् अन्ये केचन सद्वैतामृत इति पदपरिवर्तनं न कुर्वन्ति अह विष्णुः अकारः विष्णुवाचकः अस्ति कोशेऽप्यस्ति अह औ आह रामः रामौ रामाः अह औ आह अम् औ आन् इति भवति आय आभ्याम् एभ्यः आत् आभ्याम् एभ्यः अस्य विष्णोः इत्यर्थः अस्य नाम एतस्य इति न अर्थः अस्य विष्णोः द्वैतं सर्वं विष्णुमायया कृतं द्वैतं वैष्णवाः ते द्वैतिनः अद्वैतं नाम अस्य द्वैतं विष्णोर्द्वैतं कथमस्ति अर्थः किन्तु मधुसूदनसरस्वती विरचिताः श्लोकाः इति मन्ये श्रीधरस्वामिभिर्वा भवतु विरचिताः ते सर्वे अद्वैतिनः तत्र अद्वैतामृतवर्षिणी नाम अस्य विष्णोः इति विवक्षा कथञ्चिदपि न युज्यते पार्थाय प्रतिबोधितान् शार्दूलविक्रीडितछन्दसः पद्यम् इतः परमस्ति
स्रग्धर स्रक् नाम माला, मालाधारिणी इत्यर्थ स्रग्धर। म्रभ्नैर्यानां त्रयेण त्रिमुनि यतियुता स्रग्धरा कीर्तितेयम्। इयं स्रग्धरा कीर्तिता। म्रभ्नैः यानां त्रयेण, मगणः रगणः, भगणः नगणः, पुनः त्रयः यगणाः, यानां त्रयम्। यानां त्रयं नाम यः यौ याः, यं यौ यान्। यः इति शब्दः यच्छब्दः न, यगणः इत्यस्मिन् अर्थे प्रयुक्तः पारिभाषिकशब्दः यः। यानां यगणानां त्रयेण च स्रग्धरा इति वृत्तं सिद्ध्यति। त्रिमुनि यतियुता, त्रिमुनि यतियुता। प्रायः सप्तमाक्षरे प्रति सप्तमाक्षरं विरामः भवति। मुनिः नाम ऋषिः, ऋषिशब्दः सप्तवाचकः, सप्तसूचकः। त्रिमुनि यतियुता, त्रिषु स्थलेषु यतियुता भवति। सप्तमं सप्तमं सप्तमम् अर्थात् अस्मिन् छन्दसि एकविंशतिः वर्णाः भवन्ति प्रतिपादम्। तस्मात् प्रति सप्तमाक्षरं यतिस्थानं भवति। त्रिमुनयः स्युः खलु, त्रिमुनिषु यतियुक्ता भवति स्रग्धरा, यतियुता, त्रिमुनि यतियुता। प्रति सप्तमाक्षरं विरामस्थानं यतिस्थानं भवति। तर्हि म्रभ्नैर्यानां त्रयेण एकं विरामस्थानं, त्रिमुनि यतियुता एकं विरामस्थानं, स्रग्धरा कीर्तितेयम्। या सृष्टिस्रष्टुराद्या वहति विधिहुतं, या हविर्या च होत्री ये द्वे कालं विधत्तः, श्रुतिविषयगुणा या स्थिता व्याप्य विश्वं, या माहुः सर्वबीज प्रकृतिरिति यया प्राणिनः प्राणिवन्तः, प्राणिनः प्राणवन्तः प्रत्यक्षाभिः प्रपन्नः, तनुभिरवतु वः ताभिरष्टाभिरीश। एवं गच्छति। तत्र स्टाप् त्रयम्, किञ्चित् प्यासेञ्जर् ट्रैन् दीर्घमपि अस्ति, पुनः पुनः स्टाप् भवति। दीर्घः अस्ति खलु पादः ट्रैन् वत् अस्ति, पुनः पुनः विरामः। म्र इत्यनेन म ऋ म गणः म गणः रगणः म्र। भन इत्यत्र भ न भन, म्रभ्नैः मगण रगण भगण नगणैः, पुनः यानां त्रयेण यगणानां त्रयेण, त्रयः यगणाः इति सिद्ध्यति। अत्र मगणः रगणः भगणः नगणः यगणः यगणः यगणः, यगणाः त्रयः भवन्ति। एतैः पुनः प्रति सप्तमवर्णं
प्रतिसप्तमवर्णं वयम् अत्र दर्शयितुं न शक्नुमः। पादलेखनेनैव भवति, गणे न भवति। अधिकाः वर्णाः गताः भवन्ति। या सृष्टिः सृष्टुराद्या वहति विधिहुतम् याहविर्याच होत्री। या सृष्टिः संयुक्तवर्णात् पूर्ववर्ती अस्ति। सृष्टु राद्या वहति विधिहुतम् या संयुक्तवर्णात् पूर्ववर्ती अस्ति। हविर्या दीर्घवर्णः च होत्री। प्रथमं मगणः सर्वगुरुः। मगणः मातारा। रगणः राजाभा। गुरुः लघुः गुरुः। रगणः। भगणः भानस। गुरुः लघुद्वयम्। गुरुः लघुद्वयम्। पुनः नगणः सर्वलघुकः नगणः। नसल। पुनः यगणः स्यात्। यमाता लघुः गुरुद्वयम्। यमाता आगतः यगणः। पुनः यगणः सिद्ध्यति। पुनः यगणः। मृभ्नैर्यानां त्रयेण त्रिमुनीयते युता। अत्र सप्तमवर्णः भवति। अत्र हुतं सप्तमवर्णः। सत्यम्। अत्र सप्तमवर्णः। विरामस्थान। या सृष्टिस्सृष्टुराद्या वहति विधिहुतं या हविर्या च होत्री। एवं पठनं कर्तव्यमिति पूर्विकाः उक्तवन्तः। तर्हि या सृष्टिस्सृष्टुराद्या वहति विधिहुतं या हविर्या च होत्री इति वक्तुं न शक्यम् इत्यर्थः। धिक्तां धिक्तां धिगेतां। सत्यम्। अहं दृष्टवान्, बहुत्र दृष्टवान्। धिक्तां धिक्तां धिगेतां। मृदङ्गः। सत्यम्। ब्रह्मांड छत्रदण्डः। तद् मङ्गलपद्यं किमपि अस्ति खलु दशकुमारचरितस्य। शार्दूल एतदपि बहु प्रसिद्धः। स्रग्धरा महास्रग्धरा इत्यपि छन्दः अस्ति। यत् सर्वं समानम्, आदौ किञ्चित् भिन्नं। शार्दूलविक्रीडिते अपि मत्तेभ विक्रीडितम् इति अन्यत् छन्दः बहु सुन्दरमस्ति। मत्तेभ विक्रीडितम्। तस्य तथा प्रसिद्धिः नास्ति। किन्तु दक्षिणभारते देशीयकाव्येषु
शार्दूलविक्रीडित समानरूपेण एव मत्तेऽपि विक्रीडितम् अपि प्रयुज्यते। शार्दूलविक्रीडितम्। चम्पूभारतस्य मङ्गलपद्यमपि स्रग्धरा छन्दसा विरचितमस्ति। कल्याणं वो विधत्ताम् करट मदधुनी लोल कल्लोलमाला खेलल्लोलम्ब कोलाहल मुखरित दिक्चक्रवालान्तरालम् प्रत्नं वेदण्डरत्नं सतत परिचलत् कर्णताल प्ररोहद् वाताङ्कुराजिहीर्षा दर विवृतफणा शृङ्गभूषा भुजङ्गम्। श्रद्धा वाश्चारेड रामराडुद्भट धटवट कृच्छेष कोशाच्छ वर्चाः। शार्दूल श्रद्धर वाश्च अन्यः श्लोकः तादृश एव अस्ति। वाश्चारेड ध्वजदग्धृतोड्वधिपति कुद्रेड जजानिर्गणेड घोराडारुरस्सरेडुरुतरग्रैवेयकभ्राडरम् उड्वीढ्रुं नरकास्ति दृक्ति दृगिभेडार्द्राजिनाच्छच्छविः सस्तादम्बु मदम्बुदालिगलरुग्देवो मुदेवो शिवः। शार्दूल विक्रीडितम्। भूतोच्चाटन मंत्रवत् दृश्यते शिवस्तुति। स्टां क्लीं क्लूं क्लीं फ्लूं स्वाहा इति कथयन्ति भूतोच्चाटकाः मान्त्रिकाः। तथा अयं मन्त्रः अयं श्लोकः कालिदासस्य समीपमागत्य कश्चिदुक्तवान् अहम् एकसन्धिग्राही अस्मि, एकवारं शृणोमि चेत् गृह्णामि। यत्किञ्चित् भवति श्लोकः एकसन्धिग्राहिणः इति केचन आसन्। एकवारं श्लोकं शृणोति चेत् गृह्णाति। अस्मिन् कालेपि सन्ति। एकवारं पद्यं शृणोति चेत् कैच करोति, कंठस्थीकृतमिव पुनः उच्चारयति। तथा कश्चिदागतः, तदा कालिदासः एनं श्लोकं विरचितवान् इति तथा उच्यते। वाश्चारेर्ध्वजदग्धृतोड्वधिपतिः कुद्रेर्जजानिर्गणेर् घोराडारुरसरेडुरुतरग्रैवेयकभ्राडरम् उड्वीढ्रुं नरकास्ति दृष्टि दृगिभेडार्द्राजिनाच्छच्छवी सस्तादम्बु मदम्बुदालिगलरुग्देवो मुदेवो शिवा। वदतु वक्तुं न पारयति। शिवस्तुतिः मयापि सम्यक् अर्थः न ज्ञायते। वाश्चारेड् ध्वज, वाश्चारेड् नाम मकरः, वाश्चारेड् ध्वजः मन्मथः, मकरध्वजः। मन्मथस्य दग्ध दाहकः। वाश्चारेड् ध्वजदग्धृ उड्वधिपति, उड्वधिपति उड्वधिपधृक् उड्वधिपधृक् अधिपतिः न अधिपधृक्। उड्वधिपः चन्द्रः तस्य धर्ता। कुद्रेर्जजानिर्गणेट्, कुद्रेट् कुद्रः पर्वतः, कुं भूमिं धरति कुद्रः। कुद्रेट् पर्वतानाम् ईशः। कुद्रेट्
ततः जाता कुद्रेड्ज पार्वती कुद्रेड्ज जानीहि जानीहि भार्या प्रियतमा इत्यर्थः। कुद्रेड्जा एव जानीहि यस्य सः शिव इत्येव भवति। गणेट् गणराजः गणनायकः रुद्रगणनायकः एवमेव अर्थः भवति अग्रे अग्रे मया सम्यक् न ज्ञायते किन्तु एतत् पद्यं कालिदासकृतं पद्यमिति कथायां प्रसिद्धं कालिदासकाव्येषु नास्ति। तत् शार्दूलविक्रीडिका पुनः विड्व्राते ड्रामराडुद्भटधटवट कृच्छेषपोषाच्छवर्चा श्लोकः अस्ति बहवः श्लोकाः तादृशाः। मानस माघस्यापि तादृशाः श्लोकाः सन्ति। भारवी मागा भारवी वयो इतः परम् एकं वृत्तं द्रष्टव्यमस्ति अर्धसमवृत्तं पुष्पिताग्रा। समवृत्तम् इति समाप्तमिदानीम् अर्धसमवृत्तं पुष्पिताग्रा अर्थात यस्य प्रथमः तृतीयश्च पादौ समानो द्वितीयः चतुर्थश्च पादौ समानो अर्धसमवृत्तम् इति अर्धसमवृत्तलक्षणे पूर्वम् उक्तवान्। यस्य अंघ्रयो यस्य चत्वारः तुल्यलक्षणलक्षिताः यस्य चत्वारः पादाः अपि समानलक्षणयुक्ताः सन्ति तत् समवृत्तम्। यस्य पाद चतुष्केऽपि लक्ष्मभिन्नं परस्मरं यस्य वृत्तस्य चतुर्षु पादेषु अपि भिन्नं भिन्नं लक्षणं भवति तत् विषमं वृत्तम्। यस्य प्रथमाङ्घ्रिसमो यस्य तृतीयश्चरणो भवेत् द्वितीयस्तुर्यवद्वृत्तम्। प्रथमपादसमानः तृतीयपादः द्वितीयपादसमानः चतुर्थपादः अस्ति चेत् अर्धसमवृत्तम्। अर्धसमवृत्तं तत्र बहु प्रसिद्धं छन्दः पुष्पिताग्रा। पुष्पिताग्रा एवमेव अन्यदपि प्रसिद्धमस्ति वियोगिनी औपच्छन्दसिकम्। अर्धसमवृत्तम् पुष्पिताग्रा भवतां पाठ्ये अस्ति। अयुजि नयुगरेफतो यकारो युजि च जरौ युजि च नयौ जरगाश्च पुष्पिताग्रा नजौ युजि च नजौ जरगाश्च पुष्पिताग्रा। पूर्वं तत्र संज्ञानिरूपणकाले युक् नाम युगलम् इत्यर्थः समम् इत्यर्थः अयुक् नाम विषमम् इत्यर्थः इति
संज्ञाकारिकासु यद्यपि सः उक्तवान्, अत्र इदानीं तस्य आवश्यकता अस्ति। अयुजि, युक् युजौ युजः इति शब्दः, वणिक् वणिजौ वणिजः इतिवत्। सप्तम्यां युजि, अयुजि नाम विषमे। अयुजि एवं चत्वारः चरणाः भवन्ति। अयुजि विषमपादौ द्वौ, प्रथमः तृतीयः। नयुगरेफतो यकारः नगणद्वयम्, अयुजि नयुग रेफतः यकारः, रेफः नाम अत्र रगणः इत्यर्थः, यकारः नाम यगणः इत्यर्थः। रेफतः, रेफात् परं, रगणात् परं यगण। तर्हि एवं विन्यासः भवति। नगणद्वयं, सर्व लघुकः गणः नगणः अस्ति, पुनः रगणः राजाभा, पुनः यगणः। अयुजि नयुगरेफतो यकारः, युजि च युजि अर्थात समपादे, युक् नाम समम, युजि द्वितीये चतुर्थे। युजि च नजौ नगणः, पुनः जगणः, पुनः जरगाः, जगणः रगणः एकः गुरुः, जरगाः। रगा एकः गुरुः। एतत् अत्र भवति, एतत् अत्र भवति, समानम्। एतत् अर्धसमवृत्तम्। विषमवृत्तं नाम प्रतिपादं भिन्नमेव लक्षणम्। सरसिज निलये सरोजहस्ते धवलतरां शुक गंधमाल्यशोभे। श्रीसूक्तस्य खिलमन्त्रेषु भवति। शाकुन्तले अस्ति वा? अस्ति किञ्चित् पद्यं तत्र। पुष्पिताग्रावृत्तं स्वीकृत्य सर्गमेव कृतवन्तः। भारवी, मागा, श्रीहर्ष, पुष्पिताग्रा प्रसिद्धेषु अन्यतमम्। अत्र इदानीं नगणः, तत्र श्लोकं वदतु। श्लोकः कः अस्ति? कथमपि अयुजिन कथमपि विरहः पुरानसेः नयन निमीलन खिन्नया ययाते श्वसिति कथमसौ रसालशाखां चिरविरहेण विलोक्य पुष्पिताग्राम्। भवितुमर्हति, सम्यगस्ति। गीतगोविन्दस्य पद्यमिति उक्तवान्। कथमपि विरहः पुरानसेः, कथमपि
विरहः पूरा न सेहे। नयन निमीलन खिन्नया ययाते। न य न नि मीलन खिन्नया ययाते। नयन निमीलन खिन्नया ययाते। अत्र नगणः नगणः अयुजी नयुगम पुनः रेफः रगणः यगणः रेफतो यकारः अयुजी नयुग रेफतो यकारः पुनः युजि च नजौ नगणः जगणः पुनः ज रः रगणः गाः एकः गुरुः जरगाः जश्च रश्च गश्च जरगाः। उत्तरार्धमपि तथैव अस्ति। एतत् अर्धसमवृत्तम् अर्धसमवृत्तेषु एकमेव वृत्तं भवतां पाठ्ये अस्ति। वियोगिनी इत्यपि प्रसिद्धं छन्दः वस्तुतः। वियोगिनी सहसा विदधीतन क्रियाम् अविवेकः परमापदां पदम्। वियोगिनी औपच्छन्दसिकम् इत्यपि मया उक्तम्। औपराधमिमं ततः सहिष्ये यदि रम्भोरुतवाङ्गसङ्गमृष्टे। तत्रैव अस्ति औपच्छन्दसिकम्। वियोगिनी वृत्तस्यैव अन्ते एकः गुरुवर्णः तिष्ठति चेत् औपच्छन्दसिकं भवति। वियोगिनी वृत्तं समपादेषु इत्थं भवति। एकः गुरुवर्णः अधिकः भवति समपादेषु वियोगिनी वृत्ति। औपच्छन्दसिकं नाम एकः अन्तिमः गुरुवर्णः अधिकः, अन्यत् सर्वं समानमस्ति। किन्तु तत् बहुत्र प्रयुक्तं नाटके काव्ये औपच्छन्दसिकं प्रसिद्धम्, अर्धसमवृत्तं प्रसिद्धम्। पुनः शालिनी इति छन्दः अस्ति, तदपि बहु प्रसिद्धं वस्तुतः, भवतां पाठ्ये नास्ति शालिनी।
मार्गारब्धा सर्वयत्नाः फलन्ति अस्ति खलु। कारं कारं भारती चित्रवृत्ति। भारती चित्रवृत्ति। सोत्साहानां नास्त्यसाध्यं नराणां मार्गारब्धा सर्वयत्नाः फलन्ति। शालिनी वृत्तम्। शालिनी वृत्तस्य पद्यम् अभिज्ञानशाकुन्तलनाटकस्य चतुर्थाङ्के अन्ते अस्ति। अन्तिमपद्यम्। अन्तिमपद्यं न किञ्चित् पूर्वम् अन्ते अस्ति। शालिनी वृत्तस्य पद्यम्। भूमिस्तोयं खन्यमाना ददाति। सोत्साहानां नास्त्यसाध्यं नराणां मया बहवः श्लोकाः कृताः। श्लोकः न स्मर्यते। श्लोकस्य अर्थः इत्थमस्ति, सखीनां समूहे दृष्टिं वेदे जिह्वाम् आलिवाणीषु कर्णौ। वेदे जिह्वाम् आलिवाणीषु कर्णौ। वेदे जिह्वाम् आलिवाणीषु कर्णौ वाद्ये हस्तौ न स्मर्यते इदानीं। वाद्ये हस्तौ ब्रह्मणि ध्यानधारां कारं कारं भारती चित्रभूमि। वेदे सरस्वती जिह्वां स्थापितवती। वेदे जिह्वां कुर्वाण आलिवाणीषु सखीनां वचनेषु कर्णौ कुर्वाण कर्णौ स्थापयन्ति इत्यर्थः। वाद्ये वीणायां हस्तौ ब्रह्मणि ध्यानधारां कारं कारं कृत्वा कृत्वा भारती चित्रभूमिः सरस्वती आश्चर्यस्थानं जातमस्ति। श्लोक कारं कारं भारती चित्रभूमिः। शाकुन्तलस्य अन्तिमपद्यमस्ति खलु। शाकुन्तलं ददाति। शाकुन्तलस्य पंचमाङ्कस्य अन्तिमश्लोकः अन्ते अस्ति। सत्यं पंचमाङ्कस्य अन्ते सा निन्दन्ति स्वानि भाग्यानि बाला बाहूत्क्षेपं रोदितुं च प्रवृत्ता स्त्रीसंस्थानञ्चाप्सरस्तीर्थमारात् उत्क्षिप्याङ्के
ज्योतिरेनां तिरोभूत् शालिनी वृत्तमेतत् एतदपि भवतां पाठ्ये नास्ति। पुनः मञ्जुभाषिणी इति वृत्तमस्ति, तदपि बहु प्रसिद्धम्। मागेन सर्गः कृतः। सजसा जगौ भवति मञ्जुभाषिणी इभ कुम्भतुङ्गघटितेतरेतरस्तनभारदूरविनिवारितोदराः परिफुल्लगण्डफलकाः परस्परं परिरेभिरे कुकुरकौरवस्त्रियः। मञ्जुभाषिणी द्रुतविलम्बितमपि तादृशं बहु सुन्दरं, भवतां पाठ्ये तदस्ति। द्रुतविलम्बितवाहनभौ भरौ प्रियं वदा छन्दः महाकाव्ये प्रयुज्यते। क्वचित् प्रियं वदा इति छन्दः अस्ति। भुवि भवेन्न भजरैः प्रियं वदा, प्रियं वदा लक्षणम्। इतः परम् आर्याच्छन्दः अस्ति, अनुष्टुप् छन्दः अस्ति, एकः वर्गः अवशिष्टः अस्ति। आर्या अनुष्टुप् द्वाभ्यां समाप्यते।